इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् तव्यस्तव प्रियस्तोत्रं स्तुतस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः तव्यः इति तत्र आद्यं नाम तवम् अर्हति इति स्तव्यः तदर्हति इत्यर्थे यप्रत्ययः तुन्य धातोः अप् प्रत्यये तवः इति शब्दो निष्पद्यते तमर्हति इति स्तव्यः सर्वैः स्तोतुं योग्यः भगवान् इत्यर्थः तव्याय नमः तव प्रियः इति द्वितीयं नाम प्रियः स्तवो यस्य सः स्तवप्रियः अथवा स्तवे प्रियं यस्य वर्तते सः स्तवप्रियः स्तोत्रप्रियः स्तुतौ स्तुतिं श्रुत्वा सन्तुष्यते भगवान् इति कृत्वा स्तुतिप्रियः स्तोत्रप्रियः इति शब्दस्तु सुलभतया निरूपयितुं शक्यते तव प्रियः इति शब्दः तव प्रियाय नमः स्तोत्रम् इति तृतीयं नाम स्तूयते येन तत् स्तोत्रम् इति तत्र करणव्युत्पत्तिः वक्तव्या स्तूयते येन तत् स्तोत्रम् गुणकीर्तनात्मकं वाक्यम् इत्यर्थः तदपि भगवतः स्वरूपम् इति आरोपं कृत्वा स्तोत्रमेव भगवान् इत्येवं भगवतः वर्णनं क्रियते तुञ्धातोः ष्ट्रन् प्रत्यये स्तोत्रम् इति शब्दो निष्पद्यते स्तोत्राय नमः स्तुतः इति तदनन्तरं नाम तवनक्रियया विषयीकृतः इत्यर्थः तवनक्रियायाः कर्मीभूतः इत्यर्थः स्तुतः इत्यस्य यस्य स्तुतिः कृता सः भवति भगवान् स्तुतः तुञ्धातोः कर्मणि कतप्रत्ययः स्तुताय नमः चतुर्थ्यां प्रयोक्तं स्तोता इति तदनन्तरं यः स्तुतिं करोति सः स्तोता तृच् प्रत्ययः तुञ्धातोः तृच् प्रत्ययः एवञ्च स्तोत्रस्य कर्ता भक्तोऽपि भगवत्स्वरूप एव इत्येवं तादात्म्यारोपं कृत्वा स्तोता इति भगवान् वर्ण्यते स्तोत्रे नमः इति चतुर्थ्यां प्रयोगः भवति रणप्रियः इति तदनन्तरं वर्तते रणशब्देन युद्धम् उच्यते रणन्ति अत्र इति युद्धं रणः युद्धं रणशब्दे इति कश्चन धातुः तस्मात् धातोः अप् प्रत्ययः रणः इति शब्दो भवति अधिकरणार्थे अप्रत्ययः रणन्ति अत्र इति रणः प्रीङ् धातोः कप् प्रत्यये प्रियः इति शब्दो भवति प्रियः रणे यस्य सः रणप्रियः इति नाम सिद्ध्यति भगवान् कथं रणप्रियो भवति इत्युक्ते न तु रागद्वेषादिवशात् किन्तु लोकरक्षणार्थम् इत्यवगन्तव्यं तथा च लोकरक्षणार्थं यः रणे प्रीतिं स्थापयति स भगवान् रणप्रियः इति नाम्ना वर्ण्यते रणप्रियाय नमः पूर्णः इति तदनन्तरं पूर्णः इत्यत्र पुरी धातुः पुरी आप्यायने धातोः कर्तरिकतप्रत्ययः सकलैः कामैः सम्पन्नः सकलाभिः शक्तिभिः सम्पन्नः इत्यर्थे इतः परं सम्पादयितुं किमपि नास्ति इत्यर्थे पूर्णः उच्यते यस्मिन् स्वरूपे इतः परं किमपि योजयितुं न शक्यते तत् पूर्णम् इति शब्देन व्यवह्रियते पूर्णमदः पूर्णमिदम् इत्यादौ तमेव अर्थमादायापि वा भगवान् पूर्णः इति शब्देन स्तोतुं शक्यते पूर्णाय नमः पूरयिता इति एतदनन्तरं पूरणात् पूरयिता सर्वेषां न्यूनतां परिहृत्य भक्तानां न्यूनतां परिहृत्य सम्पद्भिः पूरयति भगवान् इति कृत्वा पूरयिता उच्यते पूरी धातोः न्यन्तात् तृच् प्रत्ययः पूरयिता पूरयित्रे नमः इति चतुर्थ्यां भवति पुण्यः इति एतदनन्तरं पुनाति इति पुण्यः पूण्यपवने इति धातोः यत् प्रत्यये पुण्यः इति शब्दो भवति यः स्मरणमात्रेण भक्तान् पुनाति पापं नाशयति सः भगवान् पुण्यः इति शब्देन
स्तूयते पुण्याय नमः पुण्यकीर्तिः इति एतदनन्तरं पुण्या कीर्तिरस्य इति पुण्यकीर्तिः कीर्तिः इत्यत्र कृत तन्दं संशब्दने इति धातोः कृतिन् प्रत्ययः कृतिन् प्रत्यये कृते कीर्तिः इति शब्दो भवति कृत शब्दात् कीर्तिः इति शब्दः पुण्यशब्देन श्रेयः अत्र ग्राह्यं तर्हि श्रेयो विषये शोभना कीर्तिः यस्य भगवतो वर्तते सः भगवान् पुण्यकीर्तिः इति उच्यते पुण्यकीर्तये नमः अनामयः इति अन्तिमं नाम न विद्यते आमयम् अस्य इति अनामयः आमयशब्देन पापम् उच्यते आमयाः यस्य न वर्तन्ते सः अनामयः मीन् हिंसायाम् इति धातोः अच् प्रत्यये आ इति उपसर्गे च योज्यमाने आमयशब्दः जायते आमिन आमीनाति पीडयति आमीनाति पीडयति इति आमयः व्याधिः इति वा अर्थो भवति न विद्यते आमयः यस्य सः अनामयः इति अनामयाय नमः।